देवीं ध्यायेज्जगद्धात्रीं जपाकुसुमसन्निभां बालभानुप्रतीकाशां शान्तकुम्भसमप्रभां रक्तवस्त्रपरिधानां सम्पद्विद्यावशङ्करीं नमामि वरदां देवीं कामेशीमभयप्रदाम्। देवीं ध्यायेज्जगद्धात्रीं जपाकुसुमसन्निभां बालभानुप्रतीकाशां शान्तकुम्भसमप्रभां रक्तवस्त्रपरिधानां सम्पद्विद्यावशङ्करीं नमामि वरदां देवीं कामेशीमभयप्रदाम्। देवीं ध्यायेज्जगद्धात्रीं जपाकुसुमसन्निभां बालभानुप्रतीकाशां शान्तकुम्भसमप्रभां रक्तवस्त्रपरिधानां सम्पद्विद्यावशङ्करीं नमामि वरदां देवीं कामेशीमभयप्रदाम्। देवीं ध्यायेज्जगद्धात्रीं जपाकुसुमसन्निभां बालभानुप्रतीकाशां शान्तकुम्भसमप्रभां रक्तवस्त्रपरिधानां सम्पद्विद्यावशङ्करीं नमामि वरदां देवीं कामेशीमभयप्रदाम्। देवीं ध्यायेज्जगद्धात्रीं जपाकुसुमसन्निभां बालभानुप्रतीकाशां शान्तकुम्भसमप्रभां रक्तवस्त्रपरिधानां सम्पद्विद्यावशङ्करीं नमामि वरदां देवीं कामेशीमभयप्रदाम्। देवीं ध्यायेज्जगद्धात्रीं जपाकुसुमसन्निभां बालभानुप्रतीकाशां शान्तकुम्भसमप्रभां रक्तवस्त्रपरिधानां सम्पद्विद्यावशङ्करीं नमामि वरदां देवीं कामेशीमभयप्रदाम्। देवीं ध्यायेज्जगद्धात्रीं जपाकुसुमसन्निभां बालभानुप्रतीकाशां शान्तकुम्भसमप्रभां रक्तवस्त्रपरिधानां सम्पद्विद्यावशङ्करीं नमामि वरदां देवीं कामेशीमभयप्रदाम्। देवीं ध्यायेज्जगद्धात्रीं जपाकुसुमसन्निभां बालभानुप्रतीकाशां शान्तकुम्भसमप्रभां रक्तवस्त्रपरिधानां सम्पद्विद्यावशङ्करीं नमामि वरदां देवीं कामेशीमभयप्रदाम्। देवीं ध्यायेज्जगद्धात्रीं जपाकुसुमसन्निभां बालभानुप्रतीकाशां शान्तकुम्भसमप्रभां रक्तवस्त्रपरिधानां सम्पद्विद्यावशङ्करीं नमामि वरदां देवीं कामेशीमभयप्रदाम्। देवीं ध्यायेज्जगद्धात्रीं जपाकुसुमसन्निभां बालभानुप्रतीकाशां शान्तकुम्भसमप्रभां रक्तवस्त्रपरिधानां सम्पद्विद्यावशङ्करीं नमामि वरदां देवीं कामेशीमभयप्रदाम्। देवीं ध्यायेज्जगद्धात्रीं जपाकुसुमसन्निभां बालभानुप्रतीकाशां शान्तकुम्भसमप्रभां रक्तवस्त्रपरिधानां सम्पद्विद्यावशङ्करीं नमामि वरदां देवीं कामेशीमभयप्रदाम्। देवीं ध्यायेज्जगद्धात्रीं जपाकुसुमसन्निभां बालभानुप्रतीकाशां शान्तकुम्भसमप्रभां रक्तवस्त्रपरिधानां सम्पद्विद्यावशङ्करीं नमामि वरदां देवीं कामेशीमभयप्रदाम्। देवीं ध्यायेज्जगद्धात्रीं जपाकुसुमसन्निभां बालभानुप्रतीकाशां शान्तकुम्भसमप्रभां रक्तवस्त्रपरिधानां सम्पद्विद्यावशङ्करीं नमामि वरदां देवीं कामेशीमभयप्रदाम्।
देवीं ध्यायेज्जगद्धात्रीं जपाकुसुमसन्निभां बालभानुप्रतीकाशां शान्तकुम्भसमप्रभां रक्तवस्त्रपरिधानां सम्पद्विद्यावशङ्करीं नमामि वरदां देवीं कामेशीमभयप्रदाम् देवीं ध्यायेज्जगद्धात्रीं जपाकुसुमसन्निभां बालभानुप्रतीकाशां शान्तकुम्भसमप्रभां रक्तवस्त्रपरिधानां सम्पद्विद्यावशङ्करीं नमामि वरदां देवीं कामेशीमभयप्रदाम् देवीं ध्यायेज्जगद्धात्रीं जपाकुसुमसन्निभां बालभानुप्रतीकाशां शान्तकुम्भसमप्रभां रक्तवस्त्रपरिधानां सम्पद्विद्यावशङ्करीं नमामि वरदां देवीं कामेशीमभयप्रदाम् देवीं ध्यायेज्जगद्धात्रीं जपाकुसुमसन्निभां बालभानुप्रतीकाशां शान्तकुम्भसमप्रभां रक्तवस्त्रपरिधानां सम्पद्विद्यावशङ्करीं नमामि वरदां देवीं कामेशीमभयप्रदाम् देवीं ध्यायेज्जगद्धात्रीं जपाकुसुमसन्निभां बालभानुप्रतीकाशां शान्तकुम्भसमप्रभां रक्तवस्त्रपरिधानां सम्पद्विद्यावशङ्करीं नमामि वरदां देवीं कामेशीमभयप्रदाम् देवीं ध्यायेज्जगद्धात्रीं जपाकुसुमसन्निभां बालभानुप्रतीकाशां शान्तकुम्भसमप्रभां रक्तवस्त्रपरिधानां सम्पद्विद्यावशङ्करीं नमामि वरदां देवीं कामेशीमभयप्रदाम् देवीं ध्यायेज्जगद्धात्रीं जपाकुसुमसन्निभां बालभानुप्रतीकाशां शान्तकुम्भसमप्रभां रक्तवस्त्रपरिधानां सम्पद्विद्यावशङ्करीं नमामि वरदां देवीं कामेशीमभयप्रदाम् देवीं ध्यायेज्जगद्धात्रीं जपाकुसुमसन्निभां बालभानुप्रतीकाशां शान्तकुम्भसमप्रभां रक्तवस्त्रपरिधानां सम्पद्विद्यावशङ्करीं नमामि वरदां देवीं कामेशीमभयप्रदाम् देवीं ध्यायेज्जगद्धात्रीं जपाकुसुमसन्निभां बालभानुप्रतीकाशां शान्तकुम्भसमप्रभां रक्तवस्त्रपरिधानां सम्पद्विद्यावशङ्करीं नमामि वरदां देवीं कामेशीमभयप्रदाम् देवीं ध्यायेज्जगद्धात्रीं जपाकुसुमसन्निभां बालभानुप्रतीकाशां शान्तकुम्भसमप्रभां रक्तवस्त्रपरिधानां सम्पद्विद्यावशङ्करीं नमामि वरदां देवीं कामेशीमभयप्रदाम् देवीं ध्यायेज्जगद्धात्रीं जपाकुसुमसन्निभां बालभानुप्रतीकाशां शान्तकुम्भसमप्रभां रक्तवस्त्रपरिधानां सम्पद्विद्यावशङ्करीं नमामि वरदां देवीं कामेशीमभयप्रदाम् देवीं ध्यायेज्जगद्धात्रीं जपाकुसुमसन्निभां बालभानुप्रतीकाशां शान्तकुम्भसमप्रभां रक्तवस्त्रपरिधानां सम्पद्विद्यावशङ्करीं नमामि वरदां देवीं कामेशीमभयप्रदाम् देवीं ध्यायेज्जगद्धात्रीं जपाकुसुमसन्निभां बालभानुप्रतीकाशां शान्तकुम्भसमप्रभां रक्तवस्त्रपरिधानां सम्पद्विद्यावशङ्करीं नमामि वरदां देवीं कामेशीमभयप्रदाम्
देवीं ध्यायेज्जगद्धात्रीं जपाकुसुमसन्निभां बालभानुप्रतीकाशां शान्तकुम्भसमप्रभां रक्तवस्त्रपरिधानां सम्पद्विद्यावशङ्करीं नमामि वरदां देवीं कामेशीमभयप्रदाम्